गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमस्काराः। पाठस्य आरम्भं कुर्मः। अहम् एकवारं पाठयामि, द्विवारं वदन्तु। विहान् वदति, सर्वे म्यूट् भूत्वा you also repeat as Vihan is repeating. अथ पाणिनीयसूत्रपाठे चतुर्थाध्याये प्रथमः पादः। अथ पाणिनीयसूत्रपाठे चतुर्थाध्याये प्रथमः पादः। अथ पाणिनीयसूत्रपाठे चतुर्थाध्याये प्रथमः पादः। न्याप्रातिपदिकात् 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 स्वौजसमौट् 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 षष्ठाभ्याम्भिस् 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 ङेभ्याम्भ्यस् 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 ङसिभ्याम्भ्यस् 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 ङसोऽसाम् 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 ञोऽसुप् ङियोऽसुप् ङियोऽसुप् स्त्रियाम् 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 अजाद्यतष्टाप् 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 ऋन्नेभ्यो ङीप् ऋन्नेभ्यो ङीप् ऋन्नेभ्यो ङीप् उगितश्च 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 वनोरच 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 पादोऽन्यतरस्याम् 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 टाबृचि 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 न षट्स्वस्रादिभ्यः न षट्स्वस्रादिभ्यः न षट्स्वस्रादिभ्यः मनः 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 अनो बहुव्रीहेः अनो बहुव्रीहेः अनो बहुव्रीहेः डाबुभाभ्यामन्यतरस्याम् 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 अनुपसर्जनात् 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 टिड्ढाणं द्वयसच् टिड्ढाणं द्वयसज् टिड्ढाणं द्वयसज् दघ्नैमात्रच् दघ्नं मात्रच् दघ्नं मात्रच् तयप्ठक्ठैकैक्वरपः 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 ययश्च ययश्च ययंश्च प्राचांस्फतद्धितः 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 सर्वत्र लोहितादिकतन्तेभ्यः सर्वत्र लोहितादिकतन्तेभ्यः सर्वत्र लोहितादिकतन्तेभ्यः कौरव्यमाण्डूकाभ्यां च कौरव्यमाण्डूकाभ्यां च कौरव्यमाण्डूकाभ्यां च वयसि प्रथमे वयसि प्रथमे वयसि प्रथमे
द्विगोः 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 अपरिमाणविस्ताचितकम्बल्येभ्यो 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 न तद्धितलुकि न तद्धितलुकि न तद्धितलुकि काण्डान्तात् गोत्रे काण्डान्तात् क्षेत्रे काण्डान्तात् क्षेत्रे ओके ओके क्षम्यतां का अहं तद् न दृष्टवान् काण्डान्तात् क्षेत्रे काण्डान्तात् क्षेत्रे काण्डान्तात् क्षेत्रे पुरुषात् प्रमाणेन्यतरस्याम् पुरुषात् प्रमाणेन्यतरस्याम् पुरुषात् प्रमाणेन्यतरस्याम् बहुव्रीहेरुधसोङीष् बहुव्रीहेरूधसोङीष् बहुव्रीहेरूधसोङीष् सङ्ख्याव्ययादेर्ङीप् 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 दामहायनान्ताच्च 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 अन उपधालोपिनोऽन्यतरस्याम् अन उपधालोपिनोऽन्यतरस्याम् अन उपधालोपिनोऽन्यतरस्याम् नित्यं संज्ञाच्छन्दसोः नित्यं संज्ञाच्छन्दसोः नित्यं संज्ञाच्छन्दसोः केवलमामकभागधेय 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 पाप पापापरसमानार्यकृत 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 सुमङ्गलभेषजाच्च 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 रात्रेश्चाजसौ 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 अन्तर्वत्पतिवतोर्नुक् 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 पत्युर्नो यज्ञसंयोगे पत्युर्नो यज्ञसंयोगे पत्युर्नो यज्ञसंयोगे विभाषासपूर्वस्य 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 नित्यं सपत्न्यादिषु नित्यं सपत्न्यादिषु नित्यं सपत्न्यादिषु पूतक्रतौरै च पूतक्रतोरै च पूतक्रतोरै च वृषाकप्यग्निकुसितकुसिदानामुदात्तः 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 मनोरौवा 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 वर्णादनुदात्तात्तोपधात्तो नः वर्णादनुदात्तात्तोपधात्तो नः वर्णादनुदात्तात्तोपधात्तो नः अन्यतोङीष् अन्यतोङीष अन्यतोङीष षिद्गौरादिभ्यश्च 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 जानपदकुण्डगोणस्थलभाजनागकालनीलकुश नील जानपदकुण्डगोणस्थलभाजनागकालनील जानपदकुण्डगोणस्थलभाजनागकालनील कुशकामुककबराद्वृत्यमत्रावपनाकृत्रिमाश्राणा कुशकामुककबरात् वृत्यमत्रावपना कृत्रिमाश्राणा कुशकामुककबरात् वृत्यमत्रावपना कृत्रिमाश्राणा
अस्थौल्यवर्णाच्छा वर्णनाच्छादनायो अस्थौल्यवर्णनाच्छादन वर्णानाच्छादन अस्थौल्यवर्णनाच्छादन अयोविकारमैथुनेच्छा केशवेशेषु अयो विकारमैथुनेच्छा केशवेशेषु अयो विकारमैथुनेच्छा केशवेशेषु जानपदकुण्डगोणस्थलभाजनागकालनीलकुशकामुककबराद्वृत्यमत्रा वपना कृत्रिमा श्राणास्थौल्यवर्णनाच्छादनायो विकार मैथुनेच्छा केशवेशेषु प्रयत्नं कुरु जानपदकुण्डगोणस्थलभाजनागकालनीलकुशकामुककबरात् वृत्यमत्रा वपना कृत्रिमा श्राणास्थौल्यवर्णनाच्छादना यो विकारमैथुनेच्छा केशवेशेषु जानपदकुण्डगोण शोणात् प्राचाम् ओतो गुणवचनात् वोतो गुणवचनात् बह्वादिभ्यश्च बह्वादिभ्यश्च नित्यं छन्दसि नित्यं छन्दसि भुवश्च पुंयोगादाख्यायाम् पुंयोगादाख्यायाम् इन्द्रवरुण भव शर्वरुद्रमृडहिमारण्य यवयवनमातुलाचार्याणामानुक् क्रीतात्करणपूर्वात् क्तादल्पाख्यायाम् बहुव्रीहेश्चान्तोदात्तात् अस्वाङ्गपूर्वपदाद्वा स्वाङ्गाच्चोपसर्जनादसंयोगोपधात् नासिकोदरौष्ठजङ्घा दन्तकर्णशृङ्गाच्च नक्रोडादिबह्वचः सह नैविद्यमानपूर्वाच्च नखमुखात् संज्ञायाम् दीर्घजिह्वी च छन्दसि दिक्पूर्वपदान्नीप् वाहः सख्यशिश्वीति भाषायाम्
जातेरस्त्रीविषयादयोपधात् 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 पाककर्णपर्णपुष्पफलमूलवालोत्तरपदाच्च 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 इतो मनुष्यजातेः इतो मनुष्यजातेः इतो मनुष्यजातेः ऊमुतः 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 बाह्वन्तात् संज्ञायाम् बाह्वन्तात् संज्ञायाम् बाह्वन्तात् संज्ञायाम् पङ्गोश्च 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 ऊरूत्तरपदादौपम्ये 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 संहितशफलक्षणवामादेश्च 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 कद्रुकमण्डल्वोश्छन्दसि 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 संज्ञायाम् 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 शार्ङ्गरवाद्ययोनीन् शार्ङ्गरवाद्ययोगीन् शार्ङ्गरवाद्ययोगीन् यङश्चाप् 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 आवट्याच्च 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 तद्धिताः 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 यूनस्तिः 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 अणिनोरनार्षयोर्गुरूपोत्तमयोष्यङ्गोत्रे अणियोरनार्षयोर्गुरूपोत्तमयोष्यङ्गोत्रे अणियोरनार्षयोर्गुरूपोत्तमयोष्यङ्गोत्रे गोत्रावयवात् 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 क्रौड्यादिभ्यश्च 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 दैवयज्ञिशौचिवृक्षिसात्यमुग्रि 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 काण्ठे विद्धिभ्योऽन्यतरस्याम् काण्ठे विद्धिभ्योऽन्यतरस्याम् काण्ठे विद्धिभ्योऽन्यतरस्याम् So we are doing 80 sutras in the first paryaya. We will practice these sutras now. So those who want to read, see and read. For now, you can see and read. So we have our Vyakarana scholar Namana who is there today. Namana Bhagini asti va? Te agata. So भवती वीडियो ऑन करोतु कृपया नमना भगिनी अस्तु धन्यवादः so Namana Bhagini will manage the what is saying practice. She will help you practice. So Namana Bhagini will help you practice. धन्यवादः. Namana Bhagini Vimshati Sutra. Give 20 sutras for each person. If he is ready for 20 sutras, it's okay. Otherwise, 10. okay But 20 is maximum. Don't give full sutras today. okay अस्तु आरम्भं कुर्मः प्रैक्टिस सेशन अहं स्क्रीन शेयर करोमि
अरुण कुमार महोदय आरम्भं कर्तुं शक्नुवन्ति। ज्ञाप्रातिपदिकात् आं महोदय। अथ हा। चतुर्थोऽध्यायः। अथ प्रथमः पादः। ज्ञाप्रातिपदिकात् स्वौजसमोच्छष्टाभ्याभ्यस् ङसिभ्यां ङेभ्याम्यस् ङेभ्याम्यस् ङसिभ्याम्यस् ङसोऽसां ङोऽसुप् स्त्रियाम् अजात्यतस्टाप् ऋण्येभ्यो ङीप् उकितश्च वनोरच पादोऽन्यतरस्यां ताभृचि नषत्स्वस्रादिभ्यः मनः अनोः बहुव्रीहेः ताबुबाभ्यामन्यतरस्यां ताबुबाभ्यामन्यतरस्याम् अनुपसर्जनात् टिड्ढानञ् द्वयसच् दग्नञ् मात्रच् तयपठक्ठञ् खञ् क्वरपः यञश्च प्राचां स्फतद्धितः सर्वत्र लोहितादिकतन्तेभ्यः कौरव्यमाण्डूकाभ्यां च वयसि प्रथमे। अलं महोदय। देवव्रतः द्विगोः इत्यतः। आं भगिनि। द्विगोः अपरिमाणविस्तार्चितकम्बल्यो लेभ्यो न तद्धितलुकि काण्डात् क्षेत्रे इतोपि एकवारं काण्डान्तात् क्षेत्रे काण्डान्तात् क्षेत्रे पुरुषात् प्रमाणेन्यतरस्यां बहुव्रीहेरूधसोऽमीश सङ्ख्याव्ययादेर्नीप दामहायनान्ताच्च अनौपधाल्लोकिनोऽन्यतरस्यां नित्यं छन्दसोः समानार्यकृत सुमङ्गलभेषजाच्च रात्रेश्चाधसौ अन्तर्वत्पतिवतोर्नुक पत्युर्नो यज्ञसंयोगे विभाषा सपूर्वस्य नित्यं सपत्न्यादिषु पूतक्रतोरयि च वृषाकप्यग्निकुसितकुसीदानामुदात्तः मनोरौवा वर्णादनुदात्तातोपधातो नः अन्यतोऽङीश। सम्यक्। अलं व्यास अन्यतोङीष षिद्गोरादिभ्यश्च गौरादिभ्यश्च जानपदकुण्डगोणस्थलभाजनागकालनीलकुश कामुक कबरात् वृत्यमत्रावपनाकृतिम स्थौल्यवर्णानाच्छादनायो अयोविकारमयि आच्छादनायो विकारमैथुनेच्छाकेशवेशेषु शोणात् प्राचां वोतो गुणवचनात् बह्वादिभ्यश्च नित्यं छन्दसि भुवश्च पुंयोगादाख्यानाम् पुंयोगादाख्यायाम् इन्द्रवरुण भव शर्व रुद्र मृड हिमारण्य यवयवन मातुलाचार्याणामानुक
क्रीतात् करणपूर्वात् करणपूर्वात् तादल्पाख्यायां बहुव्रीहेश्चान्तोदात्तात् दात्तात् अस्वाङ्गपूर्वपदाद्वा स्वाङ्गाच्चोपसर्जनाद् असंयोगोपधात् असंयोगोपधात् नासिकोदरजङ्घात् नासिकोदरौष्ठजङ्घादन्तकर्णशृङ्गाच्च नक्रोडादिबह्वचः सहनै विद्यमानपूर्वाच्च नखमुखात् संज्ञायां दीर्घजिह्वी च छन्दसि दिक्पूर्वपदानीप सम्यक् अस्तु इदानीं चैत्रा भगिनी वाहः नमस्ते भगिनि वाहः सख्यशिश्वीति भाषायां जातेरस्त्रीविषयादयोपधात् पाककर्णपर्णपुष्पफलमूलबालोत्तरपदाच्च इतो मनुष्यजातेः ऊमुतः बाह्वन्तात् संज्ञायां पङ्गोश्च ऊरूत्तरपदादौपम्ये संहितशपलक्षणवामादेश्च कदृकमण्डलोश्छन्दसि संज्ञायां शार्ङ्गरवाज्ञयो ङीन् यङश्चाप् आवट्याच्च तद्धिताः यूनस्तिः तद्धिताः यूनस्तिः अनिञ्योरणार्षयोर्गुरूपोत्तमयोष्यङ्गोत्रे गोत्रावयवात् क्रौड्यादिभ्यश्च अलं भगिनि इदानीं मुद्दुलक्ष्मी भगिनी आदितः पुनः या प्रातिपदिकात् ज्ञाप्रातिपदिकात् स्वौजसमौच्छष्टाभ्यां भिस्ङेभ्यां भ्यस्ङसिभ्यां भ्यस्ङसोऽसाङ्योः सुप स्त्रियाम् अजाद्यदष्टाप् अजाद्यतष्टाप् ऋन्नेभ्यो ङीप् उगितश्च वनोरच पादोऽन्यतरस्यां टाबृचि नषट्स्वस्रादिभ्यः मनः अनो बहुव्रीहेः डाबुबाभ्यामन्यतरस्याम् इतोपि एकवारं भगिनि डाबुभाभ्यामन्यतरस्याम् अनुपसर्जनात् टिड्ढाणैर्द्वयसज्दघ्नैमात्रस्तयप्ठक्ठैकैक्वरपः यञश्च प्राचांस्फतद्धितः सर्वत्र लोहितादिकतन्तेभ्यः कौरव्यमाण्डूकाभ्याञ्च वयसि प्रथमे अलं भगिनि भारती भगिनी द्विगोः अपरिमाणविस्ताचितकम्बलेभ्यो न तद्धितलुकी काण्डां तात क्षेत्रे पुरुषात् प्रमाणेन्यतरस्यां बहुव्रीहेरूढसोमेश सङ्ख्याव्ययादेरङ्गीप दामहायनान्ताच्च अनवुपधालोपिनोऽन्यतरस्यां नित्यं संज्ञा छन्दसोः केवलमामकभागधेयपापापरसमानार्यकृतसुमङ्गलभेषजाच्च रात्रेश्चाजसौ अन्तर्वत्पतिवतोर्नुक् पत्योर्नो यज्ञसंयोगे विभाषा स पूर्वस्य नित्यं सपत्न्यादिषु भूतक्रतोरै च वृषाकप्यग्निकुसितकुसीदानामुदात्तः
औरव्वा वर्णादनुदात्तात्तोपधात्तो नः अन्यतोऽङ्गेषु सम्यक् भगिनि अलम् इदानीं धन्यवादः सोनिया भगिनी अन्यतो ङीषिद्गौरादिभ्यश्च अन्यतोऽणीषिद्गौरादिभ्यश्च जानपदकुण्डगोणस्थलभाजनागकालनीलकुशकामुककपराद्वृत्यमन्त्रावपना कृत्रिमाश्रानास्थौल्यवर्णानाच्छादनाव्योविकार मैथुनेच्छाकेशवेशेषु शोणात् प्राचां वोतो गुणवचनात् बह्वादिभ्यश्च नित्यं छन्दसि भुवश्च पुंयोगादाख्यायाम् इन्द्रवरुणभव सर्वरुद्रमृदं हिमारण्ययवयवनमातुलाचार्यनामानुक् मातुलाचार्याणामानुक मातुलाचार्यानामानुक् क्रीतात् क्रीतात्करणपूर्वात् क्तादल्पाख्यायां बहुव्रीहेश्चान्तोदात्तात् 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 अस्वाङ्गपूर्वपदाद्वा स्वाङ्गाच्छोपसर्जनादसंयोगपथात् असंयोगोपधात् असंयोगोपथात् स्वाङ्गाच्छोपसर्जनादसंयोगोपथात् नासिकोदरौष्ठजङ्घदन्तकर्णशृङ्गाच्च इतोपि एकवारं भगिनि नासिकोदरौष्ठजङ्घादन्तकर्णशृङ्गाच्च नासिकोदरौष्ठजङ्घादन्तकर्णशृङ्गाच्च नक्रोडादिबह्व नक्रोडादिबह्वचः ओके नक्रोडादिबह्वचः सहनै विद्यमाना पूर्वाच्च नखमुखात् संज्ञायां दीर्घजिह्वी च छन्दसि दीर्घाचिह्विच्छन्दसि दीर्घ इस् ह्रस्व भगिनि दीर्घजिह्वी च छन्दसि ओके दीर्घचिह्विच्छन्दसि दिक्पूर्वपदाङ्गीप् वाहः अलम् त्रिपुरसुन्दरी भगिनि धन्यवादाः हरि ओम् हरि ओम् भगिनि वाहः सख्याक्षीष्वीति भाषायां जातो सख्यशिश्वीति इतोपि एकवारं भगिनि सख्यशिक्ष्वीति भाषायां जातेरस्त्रीविषयादयोपघात् अयोपधात् जातेरस्त्रीविषयादयोपधात् जातेरस्त्रीविषयादयोपघातात् अयोपधात् दयोपधात् जातेरस्त्रीविषयादयोपधात् पाककर्णपर्णपुष्पफलमूलबालोत्तरपदाच्च इतो मनुष्यजातेः पूंग उतः पूंग उतः बाह्वन्ता संज्ञाया पंगोश्च ऊरूत्तरपदात् औपम्ये संहितशफल ऊरुत्तरपदात् औपम्ये संहितशफलक्षणवामादेश्च कद्रुकमण्डल्वोच्छन्दसि संज्ञायां शाङ्गरवाद्यननो ञीन् इतोपि एकवारं शार्ङ्गरवाद्यञोङीन्
शाङ्गरवाद्यनोनीन् हाँ सम्यक् यङ्गश्चापः यङश्चाप यङ्गश्चाप् आवटायच्च आवट्याच्च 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 तद्दिताः यूनस्तिः अनिनोरनर्षयोर्गुरुपोत्तमयोष्यं गोत्रे गोत्रावयवात् प्रौढ्यादिभ्यश्च दैव यज्ञशौचिवृ अलम् अलम् धन्यवादः धन्यवादः रामकृष्ण महोदय हरि ओम् हरि ओम् महोदय ज्ञाप्रातिपदिकात् सौजसमौच्छिष्टाभ्यां भिस्ञेभ्यां भिस्ञसिभ्यां भिस्ञसौसाङ्गयोस्तुप् स्त्रियाम् अजाद्यतष्टाप् रुन्नेभ्यो ङीप् उगितश्च वनोरच पादोऽन्यतरस्यां तावृचि न षट्स्वस्रादिभ्यः मनः अनो बहुव्रीहेः डाबुभाभ्यामन्यतरस्याम् अनुपसर्जनात् तिड्ढाणन्द्व्यूप तिड्ढाणन्द्वय वरपः तिड्ढाणन्द्वय संजदघ्न मात्रस्तय कंकवरपः सारी इतोपि अभ्यासः आवश्यकः खलु यञश्च प्राचां स्फतद्धितः सर्वत्र लोहितादिकतन्तेभ्यः कौरव्यमाण्डूकाभ्यां च वयसि प्रथमे द्विगोः अलम् महोदय सम्यक् नमस्कारः उमा महेश्वर महोदय नमस्कार महोदय नमस्कारः द्विगोः इत्यतः द्विगोः ओम श्री गुरुभ्यो नमः द्विगोः अपरिमाणविस्ताचितकम्बलेभ्यो न तद्धितलुकी कम्बल्येभ्यो अपरिमाणविस्ताचितकम्बल्येभ्यो अपरिमाणविस्ताचितकम्बल्येभ्यो न तद्धितलुकी सम्यक् वा कम्बल्येभ्यो अपरिमाणविस्ताचितकम्बल्येभ्यो न तद्धितलुकी काण्डान्तात् क्षेत्रे पुरुषात् प्रमाणेऽन्यतरस्यां बहुव्रीहे रूढसोऽन्नीश संख्याव्ययादेर्नीप् दामहायनान्तच्च दामहायनान्ताच्च अन उपधालोपिनोऽन्यतरस्यां नित्यं संज्ञाच्छन्दसोः केवलमामकभागधेयपापापरसमाना अद्यकृतसुमङ्गलभेषजाच्च रात्रेच्चाजसौ अन्तर्वत्पतिवतोऽन्क पच्चिन्नो यज्ञसंयोगे विभाषानसपूर्वस्य नित्यं सपत्न्यादिषु भूतक्रतोरै च वृषाकप्यग्निकुशितकुसीदान अमुदात्तः मनोरौ वा वह्नादनुदात्तात् तोपदात्तो नः वह्नादनुदात्तात्तोपदात्तो वर्णादनुदात्तात्तोपधात्तो नः वह्नादनुदात्तात्तोपदात्. It's moving difficult.
वर्णादनुदात्तात्तोपदात्तो नः अन्यतोऽन्येष षिद्गौरादिभ्यश्च अलं महोदय जानपदपुण्य महोदय अलं अत्र धन्यवादः महोदय धन्यवादः सुब्बलक्ष्मी भगिनी इतः नमस्कारः नमस्कारः षिद्गौरादिभ्यश्च षिद्गौरादिभ्यश्च भाजनागकालनीलकुशकामुक कबराद्वृत्यमात्र वृत्यमत्रा वपना कृत्रिमाश्राणास्थौल्य वर्णानाच्छादनायो विकारमैथुनेच्छा केशवेशेषु शोणात् प्राचाम् ओतो गुणवचनात् बह्वादिभ्यश्च नित्यं छन्दसि भुवश्च पुंयोगादाख्यायाम् इन्द्रवरुण भव शर्व रुद्र मृड हिमारण्य यवनमातुलाचार्याणामानुक् क्रीतात् करणपूर्वात् क्तादल्पाख्यायाम् बहुव्रीहेश्चान्तोदात्तात् अस्वाङ्गपूर्वपदाद्वा असंयोगोपधात् स्वाङ्गाच्छोपसर्जनादसंयोगोपथात् नासिकोदरौष्ठजङ्घादन्तकर्णशृङ्गाच्च नक्रोडादिबह्वचः सह ननि विद्यमानपूर्वाच्च नखमुखात् संज्ञायां दीर्घजिह्वी च छन्दसि दिक्पूर्वपदान्नीप् वाहः अलं धन्यवादः धन्यवादः श्यामला भगिनी वाहः नमस्ते महोदय नमस्ते वाहः सख्यशिश्वीति भाषायां जातेर स्त्रीविषयादयोपधात् जातेरस्त्रीविषयादयोपधात् जातेरस्त्रीविषयादयोपधात् पाककर्णपर्णपुष्पफलमूल वालोत्तर पदाच्च इतो मनुष्यजातेः ऊङ्गुतः बाह्वन्तान् संज्ञायां पङ्गोश्च ऊरुत्तरपदादौ पम्ये संहितशफ लक्षण वामादेश्च कद्रुकमण्डल्वोच्छन्दसि संज्ञायां शाङ्गरवाद्यञोङी यङश्चाप् आवट्याच्च तद्दिताः यूनस्तिः अणियोरनार्षयोर्गुरुवोत्तमयोः श्यं गोत्रे गोत्रावयवात् क्रौड्यादिभ्यश्च सम्यक् धन्यवादः धन्यवादः भगिनी इदानीं श्रीविद्या भगिनी आदितः ज्ञाप्रातिपदिकात्
द्वौजसमौ षष्ठाभ्यां भिस्ङेभ्यां भ्यस्ङसिभ्यां भ्यस्ङसो साङ्योस्त्रियाम् अजाद्यतष्टाप् ऋन्नेभ्यो ङीप् उगितश्च वनोरच पादोऽन्यतरस्यां टावृजि नषत्स्वस्रादिभ्यः मनः अनोबव्रीहेः डाबुभाभ्यामन्यतरस्याम् अनुपसर्जनात् तयप्ठक् तयप्ठक् कञ्परपः कैङ्कैङ्क्वरपः यङश्च व्राजां स्फतद्धितः सर्वत्र लोहितादिकतन्तेभ्यः कौरव्यमाण्डूकाभ्यां च वयसि प्रथमे द्विगोः अलम् अधुना भरणेश्वरी भवति। नमस्ते भगिनी। नमस्ते भगिनी। द्विगोः अपरिमाण विस्ताचितकम्बल्येभ्यो न तद्धितलुकि काण्डान्तात् क्षेत्रे पुरुषात् प्रमाणोऽन्यतरस्यां बहुव्रीहेरुधसो निप बहुव्रीहेरुधसोनीश संख्याव्ययाधे निप दामहायनान्ताश्च उपधालोपिनोन्यतरस्यां नित्यं संज्ञाच्छन्दसोः केवलमामकभागधेयपापापरसमानार्यकृत सुमङ्गलभेषजाच्च रात्रेजाजसौ अन्तर्वत्पतिवर्तोर्नुक् पत्युर्नो यज्ञसंयोगे विभाषा सपूर्वस्य नित्यं सपत्न्यादिषु भूतक्रतोरैश्च वृषाकप्यग्निकुसितकुसिदानामुदात्तः वृषाकप्यग्निकुसितकुसितानामुक्तातः उदात्तः मनोरौवा वर्णादनुदात्तोपधात्तो नः अन्यथो वर्णादनुदात्तात्तोपधात्तो नः अनुदात्तात् इतोपि एकं वर्णादनुदात्तात् ओके वर्णाधनुधात्ता धोपधात्तो नः अन्यथो नीश अन्यतो नीश
धन्यवादः। धन्यवादाः। अखिला भगिनी, नमस्ते भगिनी। गौर, नमस्ते भगिनी। श्रीगौरादिभ्यश्च जानपदकुण्डगोणस्थलभाजनागकालनीलकुशकामुककबराधृत्यमत्रागपनाकृत्रिमाश्राणास्थौल्य वर्णानाच्छादनायो विकारमैथुनेच्छा केशवेशेषु शोणात् प्राचां वोतो गुणवचनात् शोणात् प्राचां वोतो गुणवचनात् बह्वादिभ्यश्च नित्यं छन्दसि भुवश्च पुंयोगादाख्यायाम् इन्द्रवरुणभवशर्वरुद्रमृडहिमारण्ययवयवनमातुलाचार्याणामानुक् क्रीतात् कर्णपूर्वात् तादल्पाख्यायां बहुव्रीहेश्चान्तोदात्तात् स्वाङ्गपूर्वपदाद्वा स्वाङ्गाच्चोपसर्जनादसंयोगोपधात् नासिकोदरौष्ठजङ्घादन्तकर्णशृङ्गाच्च नक्रोडादिबह्वचः सहनं विद्यमानपूर्वाच्च नखमुखात् संज्ञायां दीर्घजिह्वी च छन्दसि दिक्पूर्वपदान्नीप वाहः अलम भगिनी। पद्मावती भगिनी, वाहः। पद्मावती भगिनी श्रूयते वा? पद्मावती भगिनी म्यूट् अस्ति भवत्याः, श्रूयते वा? इदं श्रूयते, इदानीं श्रूयते वा? श्रूयते। वाहः वाहः सख्यशीश्वितो भाषायां जाते इतोपि एकवारं सख्यशिश्वितो भाषायां सख्यशिश्वीति भाषायां जातेरस्त्री विषयादयोपधात् पाककर्णपर्णपुष्पफलमूलावलोत्तरपदाच्च पाककर्णपर्णपुष्पफलमूलवालोत्तरपदाच्च इतो मनुष्यजातेः ऊनुतः बाह्वान्तात् संज्ञायां पंगोश्च ऊरुत्तरपदादोपम्ये संहितशफलक्षण वामादेश्च कद्रुकमण्डल्वोश्छन्दसि सम्यक् वा? संज्ञाया शार्गरवाद्यनो नीन् ययश्चाप अवट्यच्च आवट्याच्च तद्धिताः यूनस्तिः गुरुपोत्तमयोक्षङ्गोत्रे गोत्रावयवात् क्रौड्यादिभ्यश्च अस्तु। सुब्बराव महोदयः आदितः इदानीं। महोदय नमस्कारः। न्याप्रातिपदिकात् उच्चसूत्रं फस्ट्। ओके महोदय ओके। न्याप्रातिपदिकात् सौजस्
सौजसमोट् चष्टाभ्यां विस् नेभ्यां यस् नसिभ्यां यस् नसों नीसों नसोसां नसोसां नीवोसुप् स्त्रियाम् अजाद्यतष्टाप् पृण्येभ्यो नीप् उगितश्च मनोरच पादोन्यतरस्यां टाभृचि नाषट्स्वस्त्रादिभ्यः नाषट्स्वस्त्रादिभ्यः मनः नाषट्स्वस्त्रादिभ्यः ओकेना there is no na mahodaya na षट्स्वस्रादिभ्यः ओके yes hrasva नषट्स्वस्त्रादिभ्यः ओकेना okay नषट्स्वस्त्रादिभ्यः yes मनः अनो बहुव्रीहेः डाबुभाभ्यामन्यतरस्याम् अनुपसर्जनात् टिड्डानै दयसच् दग्रै मात्रच् महोदय दग्नै मात्रच् तयप् टकटैकै कोरपः ययश्च प्राचांष्प तद्दितः सर्वत्र लोहितादिकतं तेभ्यः कौरव्यमाण्डूकाभ्यां च वयसि प्रथमे द्विगोः ओके महोदय अन्ये केपि नमस्कारः अन्ये केपि वदन्ति अभिरामी द्विगोः नमस्काराः द्विगोः इत्यतः द्विगोः अपरिमाणविस्ताचितकम्बल्येभ्यो न तद्धितलुकि काण्डान्तात् क्षेत्रे पुरुषात् प्रमाणेन्यतरस्यां बहुव्रीहेरुधसोऽङीष संख्याव्ययादेर्नीप् दामहायनान्ताच्च अन उपधालोपिनोऽन्यतरस्यां नित्यं संज्ञा छन्दसोः केवलमामकभागधेयपापापरसमानार्यकृत सुमङ्गलभेषजाच्च रात्रेश्चारसौ अन्तर्वत्पतिवतोर्नुक् पत्युर्नो यज्ञसंयोगे विभाषासपूर्वस्य नित्यं सपत्न्यादिषु पूतक्रतोरैश्च कुसितकुसिदानामुदात्तः मनोरौवा वर्णादनुदात्तात्तोपधात्तो नः वर्णादनुदात्तात्तोपधात्तो नः अन्यतो ङीष षड्गौरादिभ्यश्च अलम् धन्यवादाः केपि पठन्ति पारायणं कुर्वन्ति अन्ये केपि अस्तु अत्र पारायणस्य अभ्यासं समापयामः इतः परं कक्ष्याम् अनुवर्तयन्ति आचार्यः राम् राम् अस्तु राम् अग्रिमसप्ताहे मिलामः।